उच्चारणस्थानानां चर्चा कृता आसीत्। तत्रापि अकूह विसर्जनीयानां कण्ठः इति उच्चारणस्थाननिर्देशकं सूत्रं वयं दृष्टवन्तः। पुनः इचुयशानां तालु इति सूत्रं वयं दृष्टवन्तः। ततः परं ऋटुरसानां मूर्धा इति सूत्रमपि जातं। ऋतुलसानां दन्ताः इत्यपि सूत्रम् अस्माभिः चर्चितं। पुनः उपपद्मानीयानाम् ओष्ठौ इति सूत्रम् अस्माकम् अन्तिमं चर्चनीयं सूत्रम् आसीत् ह्यः। तो ओष्ठस्थानं केषां भवति, ओष्ठ उच्चारणस्थानं केषां भवति इति अस्माभिः ज्ञातम् आसीत्। तर्हि उकारस्य 18 प्रकारकस्य उकारस्य पुनः पवर्गस्य उपध्मानीयवर्णयोः, यतोहि प फ इति पफाभ्यां प्रागार्धविसर्गः उपध्मानीयः भवति, तो उपध्मानीयवर्णयोः ओष्ठ उच्चारणस्थानं भवति इति अस्माभिः दृष्टमासीत्। पुनः अस्माकम् अग्रिमं सूत्रमस्ति यम ङण नानां नासिका च। किं सूत्रमस्ति? अस्तु, उच्चारणस्थानं किम् इदानीं? नासिका इति उच्चारणस्थानम् अस्ति। नासिका उच्चारणस्थानम्। अस्य स्थानिकः, तो नासिका स्थानस्य स्थानी भवति य म ङ ण न। एते स्थानिनः भवन्ति एते। तो य यश्च मश्च ङश्च णश्च नश्च इति यम ङण नाः, तेषां यम ङण नानां। पुनः यम ङण नानां अस्तु, यम ङण नानां नासिका च। पुनः सूत्रे किम् अस्ति? च इति अव्ययपदम् अपि वर्तते। च इति अव्ययपदम् अपि अस्ति। कस्मिन् सूत्रे? यम ङण नानां नासिका च इत्यस्मिन् सूत्रे। तर्हि नासिकास्थानं केषां भवति इति चेत् य इत्यस्य, पुनः म इत्यस्य, पुनः ङ इत्यस्य, ण इत्यस्य, न इत्यस्य नासिका उच्चारण स्थानं भवति। अर्थात वर्गस्य पंचम वर्णाः ये भवन्ति तेषां स्थानं नासिका भवति, किन्तु केवलं नासिका एव तेषां उच्चारण स्थानं न भवति, यतोहि अत्र च इति अव्ययपदमपि सूत्रे दत्तम् अस्ति। किम् अव्ययपदम् अस्ति? च इति अव्ययपदम् अस्ति। यम ङण नानां नासिका च, नासिका अपि तेषाम् उच्चारण स्थानं। तो अत्र च इति समुच्चयार्थः भवति। इत्युक्ते समुच्चयः क्रियते, समावेशः क्रियते चकारेण। केषां समावेशः क्रियते इति चेत् एतत् वर्गाणां पञ्चमवर्णाः सन्ति एते। तो वर्गाणाम् अन्ये ये वर्णाः सन्ति तेषां यद्यद् उच्चारणस्थानं, यथा ङ इति प्रथमवर्गस्य पञ्चमाक्षरः अस्ति, ङ इति प्रथमवर्गस्य कवर्गस्य पञ्चमाक्षरः, तो कवर्गस्य यद् उच्चारणस्थानं तदपि अस्य भविष्यत्येव। पुनः नासिका अपि, इत्युक्ते कवर्गस्य उच्चारणस्थानं किं भवति? अकूह विसर्जनीयानां कण्ठः इति अस्माभिः पठितं। तो कण्ठ उच्चारण स्थानम् अस्य कवर्गस्य उच्चारण स्थानं भवति कण्ठः। पुनः नासिका च, ङकारस्य कण्ठः अपि उच्चारण स्थानं भविष्यति, पुनः नासिका अपि उच्चारण स्थानं भविष्यति। अस्तु, यथा वयं ङ इति उच्चारयामः चेत् नासिकायाः अपि प्रयोगः भवति, कण्ठस्यापि प्रयोगः भवति। अतः ङ इत्यस्य नासिका पुनः चकार इत्यनेन स्ववर्गस्य यद् उच्चारण स्थानं तत् स्वीक्रियते। तो अस्य वर्गस्य उच्चारण स्थानं भवति कण्ठः इति, तो कण्ठ इति उच्चारण स्थानम् अपि स्वीक्रियते। तथैव
यकारस्य उच्चारणस्थानं किम्? चवर्गस्य किम् उच्चारणस्थानं भवति? कश्चन वदिष्यति वा? आम्, तालु भवति। तो इचुयशानां तालु इति सूत्रमस्ति। चवर्गस्य उच्चारणस्थानं भवति तालु। तो यकारस्य तालु अपि उच्चारणस्थानं भविष्यति, पुनः नासिका अपि भविष्यति सहैव। तथैव म इत्यस्य किम् उच्चारणस्थानं भवति? वदिष्यति वा कश्चन? मकारस्य अस्तु, उपपद्मानीयानाम् ओष्ठौ इत्यनेन। तो ओष्ठ अपि उच्चारणस्थानं भविष्यति अस्य, पुनः नासिका अपि भविष्यति सहैव। तथैव णकारस्य किं भवति? णकारस्य मूर्धा। आम्, हाँ, ऋटुरसाणां मूर्धा। मूर्धा भवति। तो मूर्धा और मूर्धया सहिता नासिका भविष्यति अस्य उच्चारणस्थानं। पुनः नकारस्य किं भवति? नकार दन्ताः। बहु उत्तमम्। तो दन्तः और दन्तेन सह अस्य उच्चारणस्थानं भविष्यति नासिका। दन्तेन सहिता नासिका इति उच्चारणस्थानं भविष्यति नकारस्य। अस्तु, इत्येव वदति यवनानां नासिका च इति सूत्रम्। अस्य अत्र चकार इति पदेनैव स्वस्ववर्गस्य उच्चारणस्थानं गृह्यते। चकारेण किं गृह्यते? स्वस्ववर्गस्य उच्चारणस्थानमपि गृह्यते। तो स्ववर्गस्य यदुच्चारणस्थानं तदपि अस्य उच्चारणस्थानं भवति, पुनः नासिका अपि। तो तेन उच्चारणस्थानेन सह नासिका एव अस्य उच्चारणस्थानं वर्गस्य पञ्चमाक्षरस्य। अस्तु, एतत् स्पष्टं वा? स्पष्टमस्ति खलु? अग्रे चलामः तर्हि। अग्रिमम् उच्चारणस्थानम् अस्माकं भवति कण्ठतालु इति। किम् उच्चारणस्थानं? कण्ठतालु। कण्ठतालु। एतत् उच्चारणस्थानबोधकं यत् पदं भवति तत् समस्तं भवति। कण्ठतालु इति पदं कीदृशं? समस्तं पदं भवति एतत्। अत्र कयोः समासः? पदद्वयम् अस्ति अत्र। कण्ठ तालु। कण्ठ अस्ति, पुनः तालु अस्ति। एवमेव वदामि। तो कण्ठ च तालु च इति कण्ठतालु। कण्ठ च तालु च इति कण्ठतालु। अत्र द्वयोः पदयोः कण्ठपदस्यापि अर्थः प्रधानं भवति, पुनः तालु इति पदस्य अर्थः अपि प्रधानं भवति। अतः द्वयोः पदार्थयोः प्राधान्यम् अत्र वर्तते। तेन अत्र कः समासः? द्वन्द्वसमासः भवति। अत्र कः समासः भवति? अत्र द्वन्द्वसमासः भवति। पुनः तालु इति पदं, तालु इति एकवचनान्तं रूपं, तालु इत्यस्य रूपं वयं ह्यः चर्चितवन्तः आसम्। तो कण्ठ तालु इति एकवचनान्तं रूपं, पुनः अत्र नपुंसकलिङ्गं वर्तते। तर्हि अत्र कीदृशः द्वन्द्वसमासः भवेत्? कश्चन वदिष्यति वा? किञ्चित् चिन्तयित्वा वदन्तु। किञ्चित् चिन्तयित्वा। इतरेतरयोगद्वन्द्वे किं भवति? समाहारे च किं भवति? आम्, एतत् सम्यक् उत्तरमस्ति। समाहार द्वन्द्वसमासः। यतोहि समाहार द्वन्द्वसमासे एव नपुंसकलिङ्ग भवति, पुनः एकवचनं च भवति। अतः कण्ठतालु इति पदे कः समासः? समाहार द्वन्द्वसमासः वर्तते। तो एतद्यदुच्चारणस्थानमस्ति, एतस्यार्थः भवति कण्ठेनापि उच्चार्यते तत्र, पुनः तालु इत्यस्यापि तत्र सहकारः भवति वर्गस्य उच्चारणे, वर्णस्य उच्चारणे। तो कण्ठतालु केषां भवति इति चेत् उच्यते
एदैतोः कण्ठतालु कयोः कण्ठतालु एदैतोः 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 इति द्विवचनान्तं रूपमस्ति। एदैतोः किं स्थानं भवति? कण्ठतालु इति उच्चारणस्थानं भवति। एदैतोः इत्यत्र द्विवचनमस्ति। कथम् इति चेत् एत च ऐच्च ऐच्च इति एदैत् एत् अत्र किं भवति? एत् पुनः ऐत् इत्यनयोः सन्धि क्रियते। तो तकारस्य स्थान एत इति पूर्णमस्ति। एत ऐत् तो तकारस्य स्थाने दकारः भवति। तो एदैत इति रूपं भवति। किं रूपं भवति? एदैत। तयोः एदैतोः इति रूपं निष्पद्यते अत्र। एदैतोः कण्ठतालु एच्च ऐच्च इति एदैतौ तयोः एदैतोः इति रूपं भवति। अत्र तकारः पूर्णमेव। तो अत्र एतद् वर्णद्वयमेव अत्र गृह्यते। कः वर्णः इति चेत् एकारः ऐकारः च एकारः पुनः ऐकारः च। अत्र तकार इति यत् कृतं त इत्यस्य यः प्रयोगः कृतः तत् केवलं स्पष्टं प्रतिपादयितुं कृतं। स्पष्टम् उच्चारणम् एकारस्य ऐकारस्य च पृथक् पृथक् भवेत् एतदर्थं मध्ये तकारस्य निवेशः कृतः वर्तते। मध्ये तकारः योजितः। अस्माकम् एतद् व्याकरणशास्त्रे तकारः यत्र योज्यते तत्र एतत् एकं सूत्रमस्ति तपरः तत्कालस्य इत्युक्ते तः यस्मात् परे भवति। तकारः यस्मात् परे भवति और तकाराच्च यः परे भवति अथवा तः यस्मात् त जिससे बाद में रहता है वो वर्ण समकाल का बोधक होता है। इत्युक्ते सः सवर्णान् न गृह्णाति। सः वर्णः सवर्णान् न गृह्णाति। तपरस्तत्कालस्य ये सूत्र है ये कहता है त जिस वर्ण के बाद हो वो वर्ण जो है वो समकाल का बोधक होता है। वो किस काल का बोधक होता है? समकाल का, अर्थात जिस काल में उच्चरित है। ह्रस्व उच्चरित है तो वो ह्रस्व का ही बोधक होगा। जैसा वो उच्चरित है उसी का बोधक होगा। वो सवर्णों का ग्रहण नहीं कराता है। लेकिन यहाँ पे जो ये ए है तकार है, यहाँ जो तपरकरण है ये समकाल के बोध के लिए नहीं है। ये क्यों है? ये सिर्फ इसलिए है कि हमको स्पष्ट पता लग सके कि यहाँ दो वर्ण हैं, एकार और ऐकार। तो एकारस्य ऐकारस्य च उच्चारण स्थानं भवति कंठतालु इति। किम उच्चारण स्थानं भवति? कंठतालु इति। एकारस्य ऐकारस्य च उच्चारण स्थानं कंठतालु। पुनः एतदपि एष एकारः, एकारस्य कति भेदाः सन्ति कश्चन वदिष्यति? 18 नास्ति, पुनः चिन्तयतु। आम् 12। कथं तस्य ह्रस्वः न भवति, दीर्घः न भवति वा? ह्रस्वाभावात्। बहु सम्यक्। अतः अत्र 12 भेदानां ग्रहणं भविष्यति एकारस्य। पुनः ऐकारस्य जी पुनः ऐकारस्यापि तथैव 12 भेदाः भवन्ति। अतः अत्र 12 भेदानां ग्रहणं भविष्यति। अतः 12 प्रकारकस्य एकारस्य पुनः 12 भेदयुतस्य ऐकारस्य उच्चारणस्थानं किं? कंठतालु इति।
ए ए इति वदामः खलु ए वदामः चेत् जिह्वा किञ्चित् तालु स्पृशति। वयं तालु कुत्र अस्ति इति ह्यः दृष्टवन्तः। एतत् तालु भवति। किञ्चित् उच्चार्य पश्यन्तु। ए वदामः चेत् कण्ठः अपि ध्वनिं करोति, पुनः जिह्वा तालु अपि स्पृशति। अतः एकारस्य उच्चारणस्थानं कण्ठतालु भवति। पुनः अग्रिमम् उच्चारणस्थानम् अस्माकं भवति कण्ठोष्ठम् इति। किम् उच्चारणस्थानं? कण्ठोष्ठम् इति। कण्ठोष्ठम् इति। अत्र कः समासः वर्तते? शुभाजी वदिष्यन्ति? नहीं, कण्ठोष्ठं सन्धि न वक्तव्यम् इदानीम्। अत्र एतद् वदन्तु, कण्ठः अस्ति, ओष्ठौ अस्ति, तो अत्र कण्ठोष्ठम् इति रूपं जातं। कण्ठश्च ओष्ठौ च इति कण्ठोष्ठम्। तो अत्र आम्, बहु सम्यक्, बहु उत्तमम्। अत्र समाहार द्वन्द्व समासः एव वर्तते, यतोहि एकवचनमपि अस्ति, नपुंसकलिङ्गमपि अस्ति। तो कण्ठोष्ठम् इति उच्चारणस्थानं कण्ठस्यापि द्योतकं कण्ठेन सह ओष्ठयोः यत्र संयोगः भवति तत् उच्चारणस्थानं कण्ठोष्ठम् इत्युच्यते। एतत् कण्ठोष्ठ उच्चारणस्थानं कयोः भवति इति चेत् ओदौतोः कण्ठोष्ठम्। ओत् च औत् च, यथा एत् च ऐत् च इति उक्तमासीत् खलु, तथैव ओत् च औत् च इति ओदौतौ, तयोः ओदौतोः। तयोः ओदौतोः। ओदौतोः इति कस्याः विभक्तेः रूपम् इति चेत् षष्ठ्याः द्विवचनस्य रूपम् अस्ति एतत्। षष्ठी विभक्तेः द्विवचनस्य रूपं। तथैव एदैतोः इत्यपि षष्ठी विभक्तेः द्विवचनस्यैव रूपम्। तो ओत् च औत् च। ओत् च औत् च इति ओदौतौ, तयोः ओदौतोः किं स्थानं भवति? कण्ठतालु इति उच्चारणस्थानं। तो ओत् इत्यनेन ओकारस्य ग्रहणं भवति, पुनः औ इत्यनेन औकारस्य ग्रहणं भवति। तो तर्हि एषः ओकारः यः अस्ति, एतस्य कति भेदाः सन्ति? ओकारस्य कति भेदाः? 12। बहु उत्तमम्। यतोहि एचां 12 इत्युक्तं वर्तते। किम् उक्तं वर्तते? एचां 12। एच प्रत्याहारे एव ओ औ इत्यपि आयाति। तो एतत् 12 प्रकारकस्य ओकारस्य, पुनः 12 प्रकारकस्य औकारस्य च किम् उच्चारणस्थानं भवति? कण्ठोष्ठम् इति उच्चारणस्थानं। यथा वयं वदामः ओ इति, तो ओष्ठयोः सहकारः तत्र अस्ति, पुनः कण्ठेन ध्वनिः निर्गच्छति। अतः ओकारस्य उच्चारणस्थानं कण्ठोष्ठम् इति। कण्ठ च ओष्ठौ च कण्ठोष्ठम्। तथैव औकारस्यापि कण्ठोष्ठम् इति उच्चारणस्थानं। पुनः अग्रिमम् उच्चारणस्थानम्। आम्, कश्चन प्रश्नः वा? कश्चन प्रश्नः अस्ति? अस्तु, अग्रे चलामः। अस्माकम् अग्रिमम् उच्चारणस्थानम् अस्ति दन्तोष्ठम् इति। किम् उच्चारणस्थानम् अस्ति? दन्तोष्ठम् इति। अत्रापि समाहार द्वन्द्व समासः एव। पदद्वयमस्ति दन्त च
आं वदन्तु। किम् अनिताजी? अनिताजी, उच्चारणस्थानं पृथक् पृथक् किञ्चित् लिखितं वा? हरि ओम जी, श्रूयते? मिताली जी, मिताली जी, एतत् उच्चारणस्थानस्य सूची निर्मिता वा? ह्यः यत् पठितम् आसीत् अस्माभिः तस्य? हा, एतत् किं करणीयं, यतोहि यदा वयं उच्चारणस्थानं पठिष्यामः पूर्णम् अस्माकम् उच्चारणस्थानं भविष्यति। ततः परम् एतत् उच्चारणस्थानम् अद्य पूर्णम्। एतस्य एका सूची अस्माभिः निर्मेया। यथा अकुह विसर्जनीयानां कण्ठ इति तु सूत्ररूपम् अस्ति, किन्तु अत्र के वर्णाः आगताः इत्युक्ते अ, क, ख, ग, घ अहं कृत्वा किञ्चित् दर्शयामि। एतत् एवं निर्मेयम्।